ओम सूर्याष्टोत्तरशतनामस्तोत्रम्। ओम घड़ी सूर्याय नमः। आज आप भगवान सूर्य का दिव्य महासूर्याष्टोत्तर शतनाम स्तोत्र श्रवण करने वाले हैं, जो कि हमने लगातार ही आपको श्रवण करने के लिए उपलब्ध कराया है। भगवान सूर्य की कृपा पाने के लिए यह विशेष स्तोत्र माना जाता है। हमारे जीवन में तरह तरह की नकारात्मक ऊर्जा होती है। इस स्तोत्र को नित्य प्रतिदिन यदि हम श्रवण करते हैं या पाठन करते हैं, हमारे मन से, तन से, घर से समस्त प्रकार की नकारात्मक ऊर्जा, नकारात्मक शक्तियां दूर हो जाती हैं। भगवान सूर्य की कृपा प्राप्त होती है, ग्रह बाधा शांत होती है, रोग बाधा से मुक्ति मिलती है, धन सौभाग्य की प्राप्ति होती है और शरीर को और मन को विशेष तेज की प्राप्ति होती है। कहा जाता है सूर्य भगवान की आराधना करने से समस्त प्रकार के ग्रह बाधा शांत होती है, क्योंकि भगवान सूर्य ग्रहों के राजा माने जाते हैं। और इस स्तोत्र के माध्यम से हम भगवान सूर्य की आराधना करते हैं और उनसे प्रार्थना करते हैं कि हमारे मन से, तन से हर प्रकार की बुराइयां, हर प्रकार का अंधेरा दूर हो जाए। चलिए सुनते हैं भगवान सूर्य का सूर्याष्टोत्तर शतनाम महास्तोत्र। सुनते रहिए, जो हमने लगातार श्रवण के लिए उपलब्ध कराया है। ओम सूर्याष्टोत्तरशतनामस्तोत्रम्। वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्रं गुह्यं वक्ष्यामि ते हितं धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु सूर्योर्यमा भगस्त्वष्टा पूषार्कं सवितारविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खवायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधो अंगारक एव च इंद्रो बिभस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्निरैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः रतं त्रेता द्वापरश्च कलिः सर्वमरास्त्रयः कलाकाष्ठा मुहूर्तश्च छपायामस्तथा क्षणः संवत्सरकरो स्वत्थः कालचक्रो विभावशुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुजः वरुणः सागरोऽसश्च जीमूतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः सृष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतो मुखः क्षयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धनवन्तरि धूमकेतु रादिदेवोदिते सुतः द्वादशात्मा रविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतो मुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः एतद् वै कीर्तनीयस्य सूर्यस्य
सूर्यामित तेजसः नाम्नामष्टशतं पुण्यं प्रोक्तमेतत् स्वयं भुवः शूरगण पितृयक्ष सवितं यसुर निशाचर सिद्धवन्दितं बरकनक हुतासन प्रभं प्रणिपतितोऽस्मि हिताय भास्करं सूर्योदये यः सुसमाहितः पठे शपुत्रदारान् धनरत्न संचयान् लभेत जाति स्मरतां नरः सदा धृतिं च मेधां च स विन्दते पुमान् इमं स्तवं देवनरस्य यो नरः प्रकीर्तयेच्छुषि सुमनाः समाहितः विमुच्यते शोकदवाग्निसागराल् लभेत कामान् मनसा यथेप्सितान् इति श्रीमहाभारते सूर्याष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। ॐ घृणिः सूर्याय नमः। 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 ॐ सूर्याष्टोत्तरशतनामस्तोत्रं वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्रं गुह्यं वक्ष्यामि ते हितं धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु सूर्योर्यमा भगस्त्वष्टा पूषार्कं सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्या पश्च तेजश्च खवायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधो अंगारक एव च इन्द्रो बिभस्वानदीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्निरैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः रतं त्रेता द्वापरश्च कलिः सर्वामरास्त्रयः कलाकाष्ठा मुहूर्तश्च छपायामस्तथा क्षणः संवत्सरकरो स्वत्थः कालचक्रो विभावशुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुजः वरुणः सागरोऽसश्च जीमूतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः सृष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः क्षयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धनवन्तरि धूमकेतु रादिदेवोदिते सुतः द्वादशात्मा रविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा
विश्वतो मुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामित तेजसः नाम्नामष्टशतं पुण्यं प्रोक्तमेतत् स्वयं भुवः शूरगण पितृयक्ष सवितं यसुर निशाचर सिद्धवन्दितं वरकनक हुतासन प्रभं प्रणिपतितोऽस्मि हिताय भास्करं सूर्योदये यः सुसमाहितः पठे शपुत्रदारान् धनरत्न संचयान् लभेत जाति स्मरतां नरः सदा धृतिं च मेधां च स विन्दते पुमान् इमं स्तवं देवनरस्य यो नरः प्रकीर्तयेच्छुषि सुमनाः समाहितः विमुच्यते शोकदवाग्निसागराल् लभेत कामान् मनसा यथेप्सितान् इति श्रीमहाभारते सूर्याष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। ॐ घृणिः सूर्याय नमः। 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 ॐ सूर्याष्टोत्तरशतनामस्तोत्रं वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्रं गुह्यं वक्ष्यामि ते हितं धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते सूर्योर्यमा भगस्त्वष्टा पूषार्कं सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खवायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधो अङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्निरैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः रतं त्रेता द्वापरश्च कलिः सर्वमरास्त्रयः कलाकाष्ठा मुहूर्तश्च छपायामस्तथा क्षणः संवत्सरकरो स्वत्थः कालचक्रो विभावशुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुजः वरुणः सागरोऽसश्च जीमूतो जीवनोरिह भूतात्रयो भूतपतिः सर्वलोकनमस्कृतः सृष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतो मुखः क्षयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धनवन्तरि धूमकेतुः
केतु रादिदेवोदिते सुतः द्वादशात्मा रविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतो मुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः नाम्नामष्टशतं पुण्यं प्रोक्तमेतत् स्वयंभुवः शूरगणपितृयक्षसवितं असुरनिशाचरसिद्धवन्दितं वरकनकहुतासनप्रभं प्रणिपतितोऽस्मि हिताय भास्करं सूर्योदये यः सुसमाहितः पठेत् सपुत्रदारान् धनरत्नसञ्चयान् लभेत जातिस्मरतां नरः सदा धृतिं च मेधां च स विन्दते पुमान् इमं स्तवं देवनरस्य यो नरः प्रकीर्तयेच्छुषि सुमनाः समाहितः विमुच्यते शोकदवाग्निसागराल् लभेत कामान् मनसा यथेप्सितान् इति श्रीमहाभारते सूर्याष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। ॐ घृणिः सूर्याय नमः। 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 ॐ सूर्याष्टोत्तरशतनामस्तोत्रं वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्रं गुह्यं वक्ष्यामि ते हितं धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु सूर्योर्यमा भगस्त्वष्टा पूषार्कं सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्या पश्च तेजश्च खवायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधो अंगारक एव च इन्द्रो बिभस्वानदीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्निरैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः रतं त्रेता द्वापरश्च कलिः सर्वामरास्त्रयः कलाकाष्ठा मुहूर्तश्च छपायामस्तथा क्षणः संवत्सरकरो स्वत्थः कालचक्रो विभावशुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुजः वरुणः सागरोऽसश्च जीमूतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः सृष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतो मुखः शयो
विशालो वरदः सर्वधातु निषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धनवन्तरि धूमकेतु रादिदेवोदिते सुतः द्वादशात्मा रविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतो मुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामित तेजसः नाम्नामष्टशतं पुण्यं प्रोक्तमेतत् स्वयं भुवः सुरगण पितृयक्ष सवितं यसुर निशाचर सिद्धवन्दितं वरकनक हुतासन प्रभं प्रणिपतितोऽस्मि हिताय भास्करं सूर्योदये यः सुसमाहितः पठे शपुत्रदारान् धनरत्न संचयान् लभेत जाति स्मरतां नरः सदा धृतिं च मेधां च स विन्दते पुमान् इमं स्तवं देवनरस्य यो नरः प्रकीर्तयेच्छुषि सुमनाः समाहितः विमुच्यते शोकदवाग्निसागराल् लभेत कामान् मनसा यथेप्सितान् इति श्रीमहाभारते सूर्याष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। ॐ घृणिः सूर्याय नमः। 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 ॐ सूर्याष्टोत्तरशतनामस्तोत्रं वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्रं गुह्यं वक्ष्यामि ते हितं धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु सूर्योर्यमा भगस्त्वष्टा उषार्कं सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खवायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधो अंगारक एव च इन्द्रो बिभस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्निरैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः रतं त्रेता द्वापरश्च कलिः सर्वमरास्त्रयः कलाकाष्ठा मुहूर्तश्च छपायामस्तथा क्षणः संवत्सरकरो स्वत्थः कालचक्रो विभावशुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुजः वरुणः सागरोऽसश्च जीमूतो जीवनोरिह भूतात्रयो भूतपतिः सर्वलोकनमस्कृतः सृष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतो मुखः क्षयो
विशालो वरदः सर्वधातु निषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धनवन्तरि धूमकेतु रादिदेवोदिते सुतः द्वादशात्मा रविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतो मुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामित तेजसः नाम्नामष्टशतं पुण्यं प्रोक्तमेतत् स्वयं भुवः सुरगण पितृयक्ष सवितं यसुर निशाचर सिद्धवन्दितं बरकनक हुतासन प्रभं प्रणिपतितोऽस्मि हिताय भास्करं सूर्योदये यः सुसमाहितः पठे सपुत्रदारान् धनरत्न संचयान् लभेत जाति स्मरतां नरः सदा धृतिं च मेधां च स विन्दते पुमान् इमं स्तवं देवनरस्य यो नरः प्रकीर्तयेच्छुषि सुमनाः समाहितः विमुच्यते शोकदवाग्निसागराल् लभेत कामान् मनसा यथेप्सितान् इति श्रीमहाभारते सूर्याष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। ॐ घृणिः सूर्याय नमः। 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 ॐ सूर्याष्टोत्तरशतनामस्तोत्रं वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्रं गुह्यं वक्ष्यामि ते हितं धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु सूर्योर्यमा भगस्त्वष्टा पूषार्कं सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्या पश्च तेजश्च खवायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधो अंगारक एव च इन्द्रो बिभस्वानदीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्निरैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः रतं त्रेता द्वापरश्च कलिः सर्वामरास्त्रयः कलाकाष्ठा मुहूर्तश्च छपायामस्तथा क्षणः संवत्सरकरो स्वत्थः कालचक्रो विभावशुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुजः वरुणः सागरोऽसश्च जीमूतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः सृष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतो
मुखः शयो विशालो वरदः शर्वधातु निषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धनवन्तरि धूमकेतु रादिदेवोदिते सुतः द्वादशात्मा रविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतो मुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः नाम्नामष्टशतं पुण्यं प्रोक्तमेतत् स्वयं भुवः शूरगणपितृयक्षसवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुतासनप्रभं प्रणिपतितोऽस्मि हिताय भास्करं सूर्योदये यः सुसमाहितः पठेत् पुत्रदारान् धनरत्नसञ्चयान् लभेत जातिस्मरतां नरः सदा धृतिं च मेधां च स विन्दते पुमान् इमं स्तवं देवनरस्य यो नरः प्रकीर्तयेच्छुषि सुमनाः समाहितः विमुच्यते शोकदवाग्निसागराल् लभेत कामान् मनसा यथेप्सितान् इति श्रीमहाभारते सूर्याष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। ॐ घृणिः सूर्याय नमः। ॐ घृणिः सूर्याय नमः। ॐ घृणिः सूर्याय नमः। ॐ घृणिः सूर्याय नमः। ॐ घृणिः सूर्याय नमः।